नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। रियल एस्टेट मेखलायाः समग्र विकसने प्रत्यक्षे विदेश निक्षेप आकर्षणे च सौदी राष्ट्रं राष्ट्रनये निर्णायक परिवर्तनं करिष्यति। आगामिनि वर्षे जनवरी मासात् आरभ्य विदेशिनः अपि सौदी राष्ट्रे भूसम्पादनं कर्तुं शक्येयुः। रियाद् जिद्दा देशेषु विशेषतया पृथक् कृतेषु प्रदेशेषु एव भूलाभार्थं कर्तुं शक्यन्ते इति किरीटाधिकारी मुहम्मद बिन सल्मान महोदयः प्रख्यापयामास। वैद्युति भारवाही यानानां सम्पादकानां कृते प्रधानमन्त्री ई-ड्रैव् पद्धतिम् अनुसृत्य 9.6 ലക്ഷം रूप्यकाणां मूल्य आनुकूल्यानि लभ्यमान पद्धतिं केन्द्रसर्वकारः प्रख्यापयामास। एतदर्थं मार्गनिर्देशश्च अधीतदिने केन्द्रगतागतमन्त्री श्री एच्.डी. कुमारस्वामी निर्देशं कृतवान् अस्ति। आहत्य 600-500 बहुपात् यानानि एव अस्यां पद्धत्याम् आगच्छन्ति। अत्रापि 100-1,000 वाहनानि दिल्ली देशात् एव। वैद्युतिवाहनानाम् आगमनं प्रोत्साहयितुम् आरब्धायाः प्रधानमन्त्री ई-ड्रैव् पद्धत्याः कालावधिः 9 मासपर्यन्तम् अस्ति। धन्यवादः।